हरि ओम् ॐ श्रीगुरुभ्यो नमः ॐ नमो भगवते वासुदेवाय श्रीमद्भागवतं तृतीयस्कन्ध अथ द्वितीयोऽध्याय श्रीसुगौवाच इति भागवतः पृष्टक्षत्रा वार्तां प्रियाश्रयां प्रतिवक्तुं न चोत्सेह औत्कण्ठ्य स्मारिदेशर पञ्जघायनो मात्रा प्रादराशायया जिता तन्नैच्छत् दजयन् बाललीलया स कथं सेवया तस्य कालेन पृष्टो वार्तां प्रति ब्रूयाद्भर्तुः पादावनुस्मरन् समुहूर्तमभूतूष्णीं कृष्णा कृसुतया तीव्रेण भक्तियोगेन निमग्नः साधु निर्वृद पुळगोद्भिन्न सर्वाङ्गो मुञ्जन्मीलदृशा सुज पूर्णार्थो लक्षिदस्तेन स्नेहप्रसरसम्प्लुद शनखैर्भगवल्लो शनखैर्भगवल्लोकनृलोकं पुनरागद विमृज्यनेत्रे विदुरं प्रत्याहोद्धव उस् उस्मयन् उद्धव उवाच कृष्णद्युमणिनिम्लोचे गीर्णो गीर्णेषु अजगरेणः किं नु न कुशलं ब्रूयां गदश्रीषु गृहेषुहं दुर्भगोपदलोगोऽयं यदवो नितरामभि ये संवसन्दो न विदुर्घनिं मीना इवोडुबम् इङ्गितज्ञा पुरुप्रौढा एकारामाश्च सात्वदा सा त्वदा मृषभं सर्वे भूतवासमं सदा देवस्य मायया स्पृष्टा ये चान्यत् असदा श्रिदा ब्राह्म्यदे तद्वाक्यैरात्मनुतात्मनोहरौ प्रदस्यादस्याद प्रदस्यातप्त तपसाम् अवि तृप्तदृशां धरधाबिम्बं लोकलोचनम् यन्मर्त्यली मायाबलं दर्शयदा गृहीतं विस्मापनं स्वस्य च सौभगर्धे परं पदं भूषणभूषणाङ्गं भूशना यद्धर्मसू नोर्वजसूये నిరీక్షుదావోగ ప్రతి వ్రజస్ దృక్భిరూ ప్రవృత్త ఢియో వదస్థు కిల కృత్యశేషా శాంతే శిధర स्वरूपैरभ्यर्थ्यमानेषु नु गम् विदात्मा परावरेशो मखदंश युक्तो ह्यजोऽपि जातो भगवान् यदाग्नि मां खेदयत्येतदजस्य जन्म विडम्बनं यद्वसुदेवगेहे व्रजे च वासोरिभयादिव स्वयं पुराद्य स्मरदो मम यदाखपादाव पादावभिवन्द्यपित्रोदाितानां प्रसीदतंकृदीनां नो, नो को वा अमुष्याङ्कृसरोज रेणुं विस्मर्तुमीषीद पुमान् विजिक्रन् यो विस्फुरत् भ्रूबिडपेन भूमेर्भरं कृदान्तेन तिरश्चकार ृष्टा भवद्भिर्ननुराजसूये कृष्णं दिशदोऽपि सिद्धि यां योगिनः संस्पृहयन्ति सम्यक् योगेन कस्तद् विरहं सहेद तथैव चान्ये नरलोगवीरा य आघवे कृष्णमुखारविन्दं नेत्रै पिबन्दो नयनाभिरामं पार्थास्त्रपूदा पदमाबुरस्याम् स्वयं तु साम्यादिशयस्त्र्यधीश स्वराज सौ राजलक्ष्म्याप्तसमस्तकामा बलिं हरद्भिश्चिर लोकपाली किरीडकूटीडितपादपीड तत्तस्य कैङ्गर्यमलं वृदा नो विग्लापयत्यङ्गयदुग्रसेनं तिष्ठन्निषण्णं परमेष्ठिदिष्ण्ये न्यबोधयद्देवनि तारयेदि अहो बगीयं स्तनकालकूडं जिखां सयापाययदप्यसाधि लेपे गतिं दादृचितां तदोन्यं कं वा दयालुं शरणं व्रजेम मन्ये सुरान् भागवतां स्त्र्यदीशे संरम्भमार्ग अभिनिविष्ट चित्तान् ये संयुगे चक्षत तार्क्ष्यपुत्र मांसे वसुदेवस्य देवख्यां जादो भोजेन्द्रबन्धने चिगीर्षुर्भगवानस्य समज्जेनाभियाजित तदोनन्द्र तदोनन्दव्रजमिद पित्रा एकादशसमास्तत्र गूढार्चित्सबलो वसत् परीदो वत्स वस्टा धारयन् विहरद् विभु यमुनोपवने कूजद्युज सङ्कुलिधां कृबे कौमारीं दर्शयं चेष्टां प्रेक्षणीयां व्रजौ कसां रुदन्निव हसन्मुग्ध स एव गोधनं लक्ष्म्या निकेतं सिधोवृषं चारयन् अनुगान् गोपान्धेणुरीरमत् प्रयुक्तान् भोजराजेन मायिन कामरूपिण लीलया व्यनुदत्तांस्तान् बालक्रीडनकानि वा पिबन्नान् विषपानेन निगृह्य भुजगादिपम् उत्थाप्यपाययद्गाव प्रकृति स्थितिं स्थितम् अयाजय गोसवेन गोभराजं द्विजोतमयि वित्तस्य चोरुभारस्य चिकीर्षन् सद्वयं विभो वर्षदीन्द्रे वर्ष को व्रजः कोपात् भग्नमाने दिविख्व गोत्रलीलातपत्रेण त्रादो भद्रानुगृह्णता शरच्छशिखरे मृष्टं रजनीमुखम् े स्त्रीणां मण्डलमण्डन श्रीहरये नीमद्भागवदे महापुराणे पारमहंस्यां संहितायं तृतीयस्कन्धे विधुरोद्धव संवादे द्वितीयोऽध्याय सर्वत्र गोविन्द नाम सङ्गीर्तनं गोविन्द गोविन्द हरि ओ